त्रिचत्वारिंशः सर्गः चैत्यप्रासाददाहः। ततः स किङ्करान् हत्वा हनुमान् ध्यानमास्थितः। वनं भग्नं मया चैत्यप्रासादो न विनाशितः। तस्मात् प्रासादमप्येवम् इमं विध्वंसयाम्यहम् इति सञ्चिन्त्य मनसा हनुमान् दर्शयन् बलम् चैत्यप्रासादमाप्लुत्य मेरुशृङ्गमिवोन्नतम् आरुरोह हरिश्रेष्ठो हनुमान् मारुतात्मजः। आरुह्य गिरिसंकाशम् प्रासादम् हरियूथपः। बभौ स सुमहातेजाः प्रतिसूर्य इवोदितः। तम् प्रधृष्य च दुर्धर्षम् चैत्यप्रासादमुत्तमम् हनुमान् प्रज्वलम् लक्ष्म्या पारियात्रोपमोऽभवत्। स भूत्वा सुमहाकायः प्रभावान् मारुतात्मजः। दृष्टमास्फोटयामास लङ्काम् शब्देन पूरयन्। तस्या स्फोटितशब्देन महता श्रोत्रघातिना पेतुर्विहङ्गमास्तत्र चैत्यपालाश्च मोहिताः। अस्त्रविज्जयताम् रामो लक्ष्मणश्च महाबलः। राजा जयति सुग्रीवो राघवेणाभिपालितः। दासोऽहम् कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः। हनुमान् शत्रुसैन्यानाम् निहन्ता मारुतात्मजः। न रावणसहस्रम् मे युद्धे प्रतिबलम् भवेत्। शिलाभिस्तु प्रहरतः पादपैश्च सहस्रशः। अर्दयित्वा पुरीम् लङ्काम् अभिवाद्य च मैथिलीम् समृद्धार्थो गमिष्यामि मिषताम् सर्वरक्षसाम्। एवमुक्त्वा महाबाहुः चैत्यस्थो हरियूथपः। ननाद भीमनिर्ह्रादो रक्षसाम् जनयन् भयम्। तेन शब्देन महता चैत्यपालाः शतम् ययुः। गृहीत्वा विविधानस्त्रान् प्रासान् खड्गान् परश्वधान्। विसृजन्तो महाकाया मारुतिम् पर्यवारयन्। ते गदाभिर्विचित्राभिः परिघैः काञ्चनाङ्गदैः। आजघ्नुर्वानरश्रेष्ठम् बाणैश्चादित्यसन्निभैः। आवर्त इव गङ्गायाः तोयस्य विपुलो महान्। परिक्षिप्य हरिश्रेष्ठम् स बभौ रक्षसाम् गणः। ततो वातात्मज क्रुद्धो भीमरूपम् समास्थितः। प्रासादस्य महान्तस्य स्तम्भम् हेम परिष्कृतम् उत्पाटयित्वा वेगेन हनुमान् पवनात्मजः। ततस्तम् भ्रामयामास शतधारम् महाबलः। तत्र चाग्निः समभवत् प्रासादश्चाप्यदह्यता। दह्यमानम् ततो दृष्ट्वा प्रासादम् हरियूथपः स राक्षसशतम् हत्वा वज्रेणेन्द्र इवासुरान्। अन्तरिक्षे स्थितः श्रीमान् इदम् वचनमब्रवीत्। मादृशानाम् सहस्राणि विसृष्टानि महात्मनाम् बलिनाम् वानरेन्द्राणाम् सुग्रीववशवर्तिनाम्। अटन्ति वसुधाम् कृत्स्नाम् वयमन्ये च वानराः। दशनागबलाः केचित् केचिद्दशगुणोत्तराः। केचिन्नागसहस्रस्य बभूवुस्तुल्यविक्रमाः। सन्ति 14 बलाः केचित् केचिद्वायुबलोपमाः। अप्रमेयबलाश्चान्ये तत्रासन् हरियूथपाः। ईदृग्विधैस्तु हरिभिः वृतोदन्तनखायुधैः। शतैः शतसहस्रैश्च कोटिभिरयुतैरपि। आगमिष्यति सुग्रीवः सर्वेषाम् वो निषूदनः। नेयमस्ति पुरी लङ्का न यूयम् न च रावणः। यस्मादिक्ष्वाकुनाथेन बद्धम् वैरम् महात्मना। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये 24 संहितायाम् सुन्दरकाण्डे चैत्यप्रासाददाहो नाम 43 सर्गः।